गोष्पदीकृतवारासिं मशकीकृतराक्षसम्। रामायण महामाला रत्नं वन्दे अनिलात्मजम्। अञ्जनानन्दं वीरं जानकी शोकनाशनम् कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। कबलीकृतमार्ताण्डं गोष्पदीकृतसागरम् तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजाया।